प्रधानमंत्री नरेंद्र मोदी देशस्य प्रथितार्थशास्त्रिभिः सह वार्ताम् अकरोत्। कोविड परम आर्थिक विषये जाता चर्चा। अर्थशास्त्रिभिः कथितं दृढार्थिक परिष्कारस्य प्राप्यते संकेतः। अद्य षोडश प्रवासी भारतीय दिवसस्य आरम्भः। प्रधानमंत्री मोदी करिष्यति समारोहस्य दृश्य श्रव्य संवाद तंत्र द्वारा उद्घाटनम्। सूरीनाम राष्ट्रपतिः चंद्रिका प्रसाद संतोखी भविष्यति मुख्यातिथिः। कोविड सूच्यौषध प्रयोगात् पूर्वं सोमवासरे प्रधानमंत्री करिष्यति देशस्य मुख्यमन्त्रिभिः साकं चर्चा। अपि च केन्द्रशासित प्रदेशानां प्रशासकाः अपि अत्र भविष्यन्ति। भाजपा दलाध्यक्षः जेपी नड्डा अद्य पश्चिम बंगालस्य यात्रां विधास्यति। कृषकाणाम् अवधानं दलस्य अभियानं प्रति प्रवर्तयिष्यते। अमेरिकायाः नवनिर्वाचितः राष्ट्रपतिः जो बाइडेनः कैपिटल हिल इत्यत्र हिंसायै ट्रम्पं दोषिणम् अमन्यत। एवं च अवरसदनस्य स्पीकर नैन्सी पेलोसी अकथयत् यत् ट्रम्पस्य अपसारणाय संविधानस्य 25 संशोधनस्य प्रयोगः कार्यः इति। अभिवादये, अहमस्मि दिव्यानंद झा। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी कोविड संक्रमण कालिकार्थिक नीति विषये भारतस्य प्रमुखैः अर्थशास्त्रिभिः समं सविस्तरं सम्भाषितवान्। अस्य उपवेशनस्य आयोजनं नीत्यायोगेन विहितम्। अद्य वित्तमन्त्री निर्मला सीतारमणः, वित्त राज्यमन्त्री अनुराग ठाकुरः, नीत्यायोगस्य वरिष्ठाः अधिकारिणः, नैके च अर्थशास्त्रिणः सहभागित्वम् आवहन्। अर्थव्यवस्थायां स्थैर्यम् आगच्छति इति सर्वैः प्रमुखैः अर्थशास्त्रिभिः प्रतिपादितम्। प्रधानमंत्री नरेंद्र मोदी कोविड सूच्यौषधाभियान विषये देशस्य समेषां राज्य केन्द्रशासित प्रदेशानां मुख्यमन्त्रिभिः, उपराज्यपालैः, प्रशासकैश्च समं सोमवासरे सविस्तरं संवादम् अनुष्ठास्यति। तत्रान्तरे कोविड सूच्यौषध प्रदान प्रक्रियायाः द्वितीयः राष्ट्रस्तरीयः पूर्वाभ्यासः ह्यः 33 राज्य केन्द्रशासित प्रदेशानां 36,700 जनपदेषु अभवत्। सूच्यौषध प्रदान प्रक्रियां सुगमीकर्तुम् अयं पदक्षेपो विहितः। कोविड सूच्यौषध प्रदानस्य द्वितीयः पूर्वाभ्यासः ह्यः 33 राज्य केन्द्रशासित प्रदेशानां 36,700 जनपदेषु अभवत्। सूच्यौषध प्रदान प्रक्रियां सुगमीकर्तुम् अयं पदक्षेपः विहितः। प्रस्तावित सूच्यौषधि लाभार्थिनां पञ्जीकरणस्य योजनायाः परीक्षणं जनपद मण्डलाधीशैः क्रियन्ताम् अस्माकं वार्ताहरः न्यगादीत् यत् सूच्यौषधस्थले प्रायशः 70,000 सूच्यौषधकर्मिणा टीकाकरणदलस्य च 3,00,000 सदस्याः सूच्यौषध प्रक्रियया प्रशिक्षिताः सन्ति। ह्यः केन्द्रीय स्वास्थ्य मन्त्रिणा डॉ हर्षवर्धन राज्य सर्वाकराणाम् अधिकारिणां चिकित्सा समुदायानां च प्रशंसा विहिता। सूच्यौषधं प्रशंसन् सः उक्तवान् यत् कोविन प्लेटफॉर्म इत्यत्र उचित भण्डारणं लाभार्थिनां परिचयं ज्ञातुं शक्यते विधातुम्। सर्वकार कृषि संघीय प्रतिनिधिनां मध्ये नवक्रमस्य वार्ता जनवरी मासस्य 15 दिनाङ्के भविता। इतः प्राक् विज्ञान भवने 8 क्रमवार्ता सञ्जाता, यत्र नवीन कृषि विधानं प्रति कृषकाणाम् आपत्तिं श्रोतुम् अपेक्षित परिवर्तनाय च सर्वकारः तत्परतां प्राकटयत्। श्री पीयूष गोयलः, नरसिंह तोमरश्च वार्तायाः समये अकथयताम् यत् सर्वकारः अनेन अधिनियमेन कृषिक्षेत्रे परिष्कारं कर्तुम् अभिलषति। सर्वकारः अकथयत् यत् वार्ताकाले वार्तालापकाले केनापि संघटनेन कृषि अधिनियम समापनाय विषयः उपस्थापितः। सर्वकारेण प्रस्तावितं यत् संघटनानि वैकल्पिक प्रस्तावं प्रेषयेयुः। सर्वोच्च न्यायालये अपि 11 दिनाङ्के कृषि अधिनियम सम्बद्ध चर्चा भविष्यति।
सर्वोच्च न्यायालयः कोविड-19 स्थितिम् अभिलक्ष्य पूर्वमपि चिन्तां प्राकटयत्, सर्वकारात् उत्तरं च अयाचत्। भाजपादलस्य अध्यक्षः जेपी नड्डा अद्य पुनः एकवारं पश्चिमबंगालं प्रति गन्तुं सज्जो वर्तते। विगत यात्रायां तस्योपरि आक्रमणस्य एकमासात् परं नूतनस्थितेः समारम्भाय नड्डा राज्यस्य पूर्वीय वर्धमान जनपदस्य यात्रां विधास्यति, यत्र कृषकपक्षे अपि वार्ता भविष्यति। अपि च कृषकेभ्यः एक मुट्ठी चावल इत्याख्या परियोजना अपि आरप्स्यते। अमेरिकादेशे जनवरी मासस्य 6-7 दिनाङ्के जातायाः कैपिटल भवन हिंस्रघटनायाः परं रेणुस्थगनं जायते, किन्तु स्थितिः पूर्ण नियन्त्रणे नास्ति, यतः अमेरिकीय प्रतिनिधिसभायाः प्रवक्त्री नैन्सी पेलोसी राष्ट्रपति डोनाल्ड ट्रम्पं तत्कालप्रभावेण तत्पदात् अपसारयितुं याचितवती। तत्रैव FBI संस्था हिंसायां सम्मिलितजनानां दण्डनाय सन्नद्धा वर्तते। अमेरिकायाः नवनिर्वाचित राष्ट्रपतिः जो बाइडेनः कैपिटल हिल इत्यत्र हिंसायै ट्रम्पं दोषिणम् अमन्यत। एवं च अवरसदनस्य स्पीकर नैन्सी पेलोसी अकथयत् यत् ट्रम्पस्य अपसारणाय संविधानस्य 25 संशोधनस्य प्रयोगः कार्यः इति। ट्विटर इति सामाजिकान्तर्जालपटलेन अमेरिकीय राष्ट्रपतेः डोनाल्ड ट्रम्पस्य ट्विटर लेखा स्थायिरूपेण प्रतिबन्धिता। ट्विटर समवायेन लिखितं यत् तदीयैः सद्यस्तन ट्वीट सन्देशैः हिंस्रघटनाः प्रवृद्धाः, अतः समीक्षानन्तरं राष्ट्रपतेः ट्रम्पस्य लेखा स्थायिरूपेण निलम्बिता। अत्र ध्यानास्पदं तथ्यमस्ति यत् ट्रम्पस्य लेखेयं मासस्यास्य 6 दिनाङ्के अपि 12 होरावधेः कपाटितासीत्। आतंकवादी गतिविधिषु वर्तमानाय जकीउर रहमान लखवी इत्यस्मै पाकिस्तानस्य न्यायालयेन 15 वर्षाणां दण्डनं विहितम्। लखविने टेरर फंडिंग इत्यस्य प्रकरणे दण्डनं विहितम्। लखवी मुम्बय्याक्रमणस्य पूर्वसज्जायाः आरोपी वर्तते। प्रत्युत पाकिस्तानम् आतंकि संघटनेषु विगत दिनेषु प्रक्रियां कुर्वत् दरीदृश्यते। एवं अनुमन्यते यत् वैश्विक प्रभावकारणात् एवं करणीयम् अस्ति। प्रायः फेब्रुवरी मासे AFTF इत्यस्य प्रमुखोपवेशनं निश्चितम् अस्ति। पाकिस्तानं तस्य ग्रे सूच्यां वर्तते। FATF इत्यनया संस्थया टेरर फंडिंग इति प्रकरणे पाकिस्तानं कठोर प्रक्रियायै कथितम्। प्रक्रियायाः अभावे सूच्याः निष्कासनाय उक्तमस्ति। अस्यां स्थितौ इमरान प्रशासनम् आर्थिकस्थितेः नियन्त्रणाय प्रयत्नरतं वर्तते। मसूद अजहर विरुद्धं निगडनादेशः अस्य एव प्रमाणम् अस्ति। पाकिस्तानेन कृता लखवी विषयक प्रक्रिया भारतीय विदेश मन्त्रालयेन केवलं दर्शनीयता इति कथिता। विदेश मन्त्रालयस्य प्रवक्ता अनुराग श्रीवास्तवः अकथयत् यत् एशिया पैसिफिक ज्वाइंट ग्रुप फाइनेंशियल एक्शन टास्क फोर्स इत्यनयोः फेब्रुवरी मासे उपवेशनं विद्यते। एतादृश्यां स्थितौ दर्शनीय निर्णयः स्वीकरणं पाकिस्तानस्य स्वभावः वर्तते। It has become routine for Pakistan to come up with such farcical actions prior to important meetings. UN proscribed entities and designated terrorists act as proxies for Pakistani establishment to fulfill its anti-India agenda. It is for the international community to hold Pakistan to account and ensure that it takes credible action against terror groups, terror infrastructure, and individual terrorists. It has become routine for Pakistan to भारत यात्रारतः फ्रांस राष्ट्रपतेः कूटनीतिक परामर्शदः एमानुएल बोनः प्रधानमन्त्रिणं नरेन्द्र मोदिनम् अमिलत्। प्रधानमन्त्री भारत फ्रांस देशीय रणनीतिक सहमत्यातंकवादान्तर्जालीय सुरक्षा रक्षा सामरिक सहयोग विषयेषु प्रगतिम् अभिलक्ष्य सन्तोषं प्राकाशयत्। श्री बोनः सामुद्रिकं बहुपाक्षिकं च सहयोगं समेत्य विभिन्न विषयेषु क्षेत्रीय वैश्विक विषयेषु चर्चा विहिता। भारत ऑस्ट्रेलिया देशयोर्मध्ये सिडनी नगरे अनुवर्तमानायाः क्रिकेट निकष स्पर्धा मालिकायाः तृतीय स्पर्धायां द्वितीय दिवसावसानं यावत् भारतेन प्रथमपाल्यां क्रीडकद्वयस्य हानिपुरस्सरं 96 धावनाङ्काः समर्जिताः।
रोहित शर्मा शुभमन गिलः च भारतस्य उत्तमसमारम्भं कृतवन्तौ। प्रियाः दर्शकाः, वैश्विक ज्ञान विज्ञान संवलितः एतत् क्रमिकः वार्तावली इति साप्ताहिकस्य संस्कृत कार्यक्रमस्य नूतनाङ्क प्रसारणम् अद्य सायं 6 वादने डीडी न्यूज वाहिन्या विधास्यते। अस्य पुनः प्रसारणं श्वः अर्थात् रविवासरे 11:30 वादने भविष्यति। दया शौच मिहित शौचम् परार्थिना शिक्षणाधीनं शिक्षकाधीनं तादृशी वृत्तिः घटनिर्माणं शिक्षकैः करणीयम्। प्राचीनो गुरुकुल शिक्षा पद्धति प्रशिक्षण प्रचालनस्य स्वकीयायाः यात्रायाः सम्पूरितानि 25 वर्षाणि। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।